महान्तेन पाद्य आचमनीय अर्घ्याणि दत्त्वा नवाक्षरीमूलेन पाद्याचमनार्घ्याणि दद्यात्। ॐ ऐं हृदयाय नमः। ॐ ह्रीं शिरसे स्वाहा। ॐ क्लीं शिखादेवी। ॐ चामुण्डायै कवचाय हुं। ॐ विद्ये नेत्रत्रयाय भूषणे। नवाक्षरीमूलेन अस्त्राजपदे मूलमन्त्रपूर्वकम् आद्यम् अर्घ्यमाचमनीयं मधुवर्गस्नानं पुनः शुद्धोदकस्नानं दुकूलवस्त्रसमर्पणं सुगन्धायुध गन्धलेपनं कस्तूरी कुङ्कुमसमर्पणं वज्रगोमेदकस्फटिकरत्नकिरीटसमर्पणं यज्ञोपवीतधारणं रजतकटिसूत्रसमर्पणं माणिक्यनासिकाभरणं प्रवालकर्णाभरणं मौक्तिकाखण्डहारं माङ्गल्यसूत्रं इन्द्रनीलरत्नायुध उड्यानं वैडूर्यहस्ताभरणं मरगद अङ्गुल्याभरणं पादाङ्गुल्याभरणम् इत्यादि रत्नस्वर्ण आभरणादीन् मनसा मानसिकेन समर्प्य दाडिमीफलं निवेद्य। ॐ मादः यावत् बिम्बेषु योजनं तावत्त्वं प्रीतिभावेन कुम्भेऽस्मिन् सन्नदी भव सुप्रीता भव सुप्रसन्ना भव वरदा भव देवी प्रसीद प्रसीदेति विज्ञाप्य स्वागतार्घ्यं दत्त्वा सकलाराधनै सुवर्जितम्। पुनः अध्याय देवतान् आराध्य प्रथमाध्यायकुम्भे प्रेरणं प्रोक्ष। महाकाली चण्डिकासनाथ नमः। महाकालचण्डिकामूर्तये नमः। खड्गं चक्रगदेजापरिकानि शूलं पुसुण्डीं शिरः। खड्गं करे तृणीनां सर्वाङ्गगूढावृतां। नीलास्पद्युदिवास्य पाददशकां सेवे महाकालिकां। रामदुर्गपते कमलजो अन्तं मधुकैटभं। ऐन्द्रीक्ले महाकाल मधुकैटभवद अध्याय प्रथमाध्याय महाकाली चण्डिकाम् आवाह्य। पुनः प्रदक्षिणार्घ्यं दत्त्वा द्वितीयाध्यायारम्भे अनन्तधर्मज्ञानवैराग्येश्वरगुरुयोर्मध्ये महालक्ष्मी चण्डिकासनाथ नमः। महालक्ष्मी चण्डिकामूर्तये नमः। शस्त्रपरशूकदेषु पुरुषं पद्मं धनकुण्डिका। दण्डं सत्यमसञ्जर्मजलजं गण्डां सुराभाजनं। शूलम्बाणसुदर्शने चतुर्थीमस्ते प्रसन्नानना। देवी शैलमर्दिनीं महालक्ष्मीं सरोजस्मिता। ॐ श्री महालक्ष्मी चण्डिकायै विच्छेदमाकुलेनावाक्यावाहनादि विग्रहः प्रदक्षिणार्घ्यं दत्त्वा। तृतीयाध्याय देवता शङ्करी चण्डिकासनाथ नमः। शङ्करी चण्डिकामूर्तये नमः। निर्वाणसहस्रकाञ्चमरुणक्षौमां शिरोमालिका रक्तारक्तपयोधरां विद्यामभीतिं वरम्। हस्ताब्जे ददतीं त्रिनेत्रविलसद्वक्तारविन्दश्रियम्। देवीं बद्धहिमां सुरत्नमुकुटां वन्दे रविन्दस्थिताम्। ॐ श्री शङ्करी चण्डिकायै नमः। मुनेनावाक्यं मुद्राः प्रदर्श्य अर्घ्यं दत्त्वा। चतुर्थाध्यायं प्रोक्षान्तर्मज्ञानवैराग्येश्वरमुदयमध्ये जयदुर्गा चण्डिकासनाथ नमः। दुर्गा चण्डिकामूर्तये नमः। कालाप्रभां कटाक्षे रविकुलभैरां मौलिमध्येन्द्रेगां शङ्करं चक्रप्रभां स्कन्दाधूरां दुर्गुणमखिलं तेजसा पूरयन्तीं ध्याये दुर्गां जयाख्यां त्रिशतपरिवृतां सेवितां सिद्धिकामैः। ॐ ह्रीं जयदुर्गा चण्डिकादेवी महामूलेनावाक्य आवाहनादियोनिमुद्रान्तं दर्शन्त्यं दत्त्वा। पञ्चमाध्याय सरस्वती चण्डिकासनाथ नमः। पञ्चमाध्याय सरस्वती चण्डिकामूर्तये नमः। शूलहराणि शङ्खमुसले चक्रं धनुस्सायकं। हस्ताब्देन्द्रां गणान्तविलसत् सुतुल्यप्रभां गौरी देहसमुद्भवां त्रिजगताम् आधारभूतां महा। दुर्गामत्र सरस्वती मनुपदे शुम्भादिदैत्यार्तिनी। ॐ पञ्चमाध्याय महासरस्वती चण्डिकायै विच्छे नमः। मूलेनावाक्य आवाहनादिमुद्राभ्यर्घ्यं दत्त्वा। षष्ठाध्याय देवता पद्मावती चण्डिकासनाथ नमः। पद्मावती चण्डिकामूर्तये नमः। नागाधीश्वरविट्टरां मणिमनोत्तं सौररत्नावली। भास्वदेहनदां दिवाकरनिभां नेत्रत्रयोद्भासितां। कुम्भकपालनिगरिजगरां चन्द्रार्धचूडाम्बरां। सर्वज्ञेश्वरभैरवाहृदयां पद्मावती शिक्षते। पद्मावती चण्डिकायै विच्छे नमः। मूलेनावाक्य मुद्राः प्रदर्श्य अर्घ्यं दत्त्वा। सम्प्रोक्ष्य श्री राजमालिकी चण्डिकासनाथ नमः। राजमालिकी चण्डिकामूर्तये नमः। ध्यायेकं रत्नपीठे सुगगलपठितं शृण्वतीं श्यामलाङ्गी। रामलयीपादयन्ति। हाराबद्धमाना नियमेन विलसच्छोदिकां रक्तवस्त्रा। धर्मचिन्तां चित्रगोत्पादिबाला। सप्तमाध्याय देवता श्री राजमालिंगी चंडिकादेवी विच्छेन महामूलेनावाक्य आवाहनादिमुद्राः अर्घ्यं दत्त्वा। अष्टमाध्याय देवता भवानी चंडिकासनाय नमः। भवानी चण्डिकामूर्तये नमः। करुणां करुणां तरङ्गिताक्षीं धृतपाशाङ्कुशपुष्पबाणजाभां इमां गिरावृतामधूतेरहमित्येव विभावने भवानी। गौरी भवानी चंडिकादेवी विच्छेन महामूलेनावाक्य मुद्राः प्रदर्शयर्घ्यं दत्त्वा। नवमाध्याय देवता अर्धाम्बिका चंडिकासनाय नमः। नवमाध्याय देवता अर्धाम्बिका चण्डिकामूर्तये नमः। मन्दूककाञ्चननिभं रुचिराक्षमाला वाजामुरैरवरदां निजबाहुदण्डैः बिभ्राणबिन्दुसकलाभरणं त्रिनेत्रा अर्धाम्बिके चमनिशं बभुराश्रयामि। अर्धाम्बिका चण्डिकाचरमावाक्यार्घ्यं दत्त्वा। दशमाध्याय देवता सौभाग्य कामेश्वरी चण्डिकासनाय नमः। सौभाग्यकामेश्वरी चण्डिकामूर्तये नमः। सप्तहेमरुचिरां रविचन्द्रवह्निं नेत्रां चतुस्वरयुतां कुसवासुशूलम् रमेन्दुदेशरतीं शिवशक्तिरूपां कामेश्वरीयति भजामि धृतेन्दुलेखाम्। श्री कामेश्वरी चण्डिकाचरमावाक्यमुद्राः प्रदर्शयर्घ्यं दत्त्वा। एकादशाध्याय देवता श्री भुवनेश्वरी चण्डिकासनाय नमः। भुवनेश्वरी चण्डिकामूर्तये नमः। बालरविद्युद्बिन्दुकिरीटां तुङ्गभुजां नयनत्रययुक्तां नयनमुखी वरदां गुरुबालाभीतिकरां प्रपदे भुवनेशी। भुवनेश्वरी चण्डिकाचरमावाक्यमुद्राः प्रदर्शयर्घ्यं दत्त्वा। द्वादशाध्याय देवता श्री अग्निदुर्गा चण्डिकासनाय नमः। दुर्गा चण्डिकामूर्तये नमः। विद्युद्धामसमप्रभां मृगपति स्कन्दस्थितां भीषणां कन्यापुत्रबालकेन वसद्धस्ताभिरासेवितां शास्ते चक्रगदासिकेन शिखां चारुं गुणं तर्जनीं विभ्राणामलां निद्रां दुर्गां त्रिनेत्रां भजे। गौरी अग्निदुर्गा चण्डिकाचरमावाक्यमुद्राः प्रदर्शयर्घ्यं दत्त्वा। त्रयोदशाध्याय देवता श्री शिवाधारिका चण्डिकासनाय नमः। शिवाधारिका परमेश्वरी श्रीविद्या सत्यचण्डिकामूर्तये नमः। बालार्कमण्डलाभासां चतुर्बाहुं त्रिलोचनां बालामुडवराभीतिं धारयन्तीं शिवां भजे। शिवाधारिका परमेश्वरी श्रीविद्या सप्तशती चण्डिकाजी नमो महामुनेनावाक्या मुद्राः प्रदर्शयर्घ्यं अर्घ्यं दत्त्वा। दत्त्वा। एतेषाम् अध्याय देवताभ्यो नमः। सकलाराधनैः सुवर्जितं चण्डी आवरणपूजादिकं कुर्युः। प्रार्थ्य देवी सर्वजगन्मातः जगदानन्दकारिणि नवाभरणपूजार्थम् अनुज्ञां देहि मे श्रिये। अनुज्ञां सम्प्रार्थ्य प्रथमाभरणे षट्कोणे पश्चिमकोणे सरस्वती ब्रह्माभ्यां नमः। नैऋत्कोणे गौरी रुद्राभ्यां नमः। वायुकोणे लक्ष्मी ऋषिकेताभ्यां नमः। पूर्वकोणे अष्टादुर्गादी नमः। आग्नेयकोणे दशानादी नमः। ईशानकोणे अष्टभुजादी नमः। रजाध्येत्रायुंसार सर्पान् मां शरणागतम्। भक्त्या समर्पयतुभ्यं प्रथमाभरणार्चनम्। अनेन प्रथमाभरणार्चनेन भगवति महाकाली महालक्ष्मी महासरस्वती त्रिगुणात्मस्वरूपिणी परमेश्वरी प्रीयता। अथ द्वितीयावरणे पुनः षट्कोणेषु पूर्वादिक्रमेण नन्दजाजी नमः, पवरक्तचण्डिकाजी नमः, सागपत्री नमः, दुर्गाजी नमः, भीमाजी नमः, ब्राह्मणी नमः, मध्ये चण्डिकाजी नमः, दयाभ्येत्राय संसार सर्पान् मां शरणागतः। समर्पयेतुभ्यं द्वितीयावरणार्चनं। द्वितीयावरणार्चनेन भगवती श्री महाचण्डिका परमेश्वरी प्रीयता। द्वितीयावरणे षट्कोणाग्रही आग्नेयादिदिक्षु ॐ जयादी नमः, ॐ जयादी नमः, ॐ पराजितादी नमः, ॐ अपराजितादी नमः। षट्कोणवाक्ये दक्षिणभागे भीमा नमः, उत्तरभागे महिषाद नमः। ॐ दयाभ्येत्राय संसार सर्पान् मां शरणागतं भक्त्या समर्पयेतुभ्यं द्वितीयावरणार्चनम्। अनेन द्वितीयावरणार्चनेन भगवती महाकाली भगवती मा चण्डिका परमेश्वरी प्रीयता। अथ चतुर्थावरणे पूर्वादिदिक्षु ॐ ब्राह्मे नमः, माहेश्वरी नमः, ॐ बहुमार्गे नमः, वैष्णवे नमः, वाराही नमः, नारसिंहे नमः, ऐन्द्रे नमः, चामुण्डाय नमः, मध्ये चण्डिकायै नमः, दयाब्देत्राय संसार सर्पान् मां शरणागतम्। समर्पयेतुभ्यं तुरीयावरणार्चनमनेन तुरीयावरणार्चनेन भगवती श्री महाचण्डिका परमेश्वरी प्रीयता। अथ पञ्चमावरणे पूर्वादि ॐ अस्थिराङ्गभैरवां रुद्रभैरवाय नमः, चण्डभैरवाय नमः, क्रोधभैरवाय नमः, उन्नतभैरवाय नमः, कपालभैरवाय नमः, भीषणभैरवाय नमः, संहारभैरवाय नमः। मध्ये चण्डिकायै नमः, दयाब्देत्राय संसार सर्पान् मां शरणागतं भक्त्या समर्पयेतुभ्यं पञ्चमावरणार्चनम्। अनेन पञ्चमावरणार्चनेन भगवती महाचण्डिका परमेश्वरी प्रीयता। षष्ठावरणे ॐ विष्णुराजाय नमः, चेतनायै नमः, ॐ नमः, ॐ निद्रायै नमः, ॐ सुधायै नमः, छायायै नमः, ॐ शक्ति नमः, त्रिगुणायै नमः, ॐ शान्ति नमः, ॐ जाति नमः, लज्जायै नमः, शान्त्यै नमः। ఓం శ్రద్ధాదీ నమః కాంతి నమః। ఓం లక్ష్మీ నమః ధృత్యై నమః। ఓం వృద్ధి నమః శృతి నమః। ఓం దయాయై నమః తుష్ట్యై నమః। ఓం బుద్ధి నమః మాత్రే నమః। ఓం భ్రాంతి నమః చింత్యై నమః మధ్యే చండికాయై నమః దయాప్తేంద్రాయ సంసార సర్పాం మాం శరణాగతం। సమర్పదే షట్టావరణార్చన అనేన షట్టావరణార్చన భవతి చండికా పరమేశ్వరీ సప్తమావరణే। ఓం పూర్వాది రం ఇంద్రాది నమః రం అగ్నే నమః యం యమాది నమః షం నృతే నమః। ఈశాన దక్షిణదః అం బ్రహ్మణే నమః వారుణస్య దక్షిణే హ్రీం శేషాయ నమః। సమర్పయతుభ్యం సప్తమావరణార్చన అష్టమావరణే పూర్వాది ఓం వజ్రాది నమః సంసక్తే నమః దండాయ నమః మధ్యే చండికాయ నమః దయాప్తేంద్రాయ సంసార సర్పాన్ మాం శరణాగతం ప్రత్యావర్తయతుభ్యం అష్టమావరణార్చనం।